इयम् आकाशवाणी सम्प्रति वार्ताः श्रूयन्ताम्। प्रवाचकः नरेन्द्रदत्त सेमवालः। आदौ मुख्यवार्ताः। उपराष्ट्रपतिः जगदीप धनखडः उक्तवान् यत् पुनरुत्थानशीलः अफ्रीका देशः उदीयमानं भारतं च दक्षिण सहयोगाय प्रोत्साहनं दातुं शक्नोति। प्रधानमन्त्री नरेन्द्र मोदी अद्य पोलैण्ड यूक्रेन देशयोः त्रिदिवसीयायां यात्रां समारभत। यात्रावधौ अद्य सायं एकस्मिन् सामुदायिक कार्यक्रमे भागं गृहीत्वा तत्रत्य भारतीय समुदायेन सह संवादं च विधास्यति। अद्य नवदिल्ल्याम् अन्तर्जालमाध्यमेन चरमपन्थ प्रचारेति विषयम् अधिकृत्य द्विदिवसीयं यूरोपीय संघ भारत ट्रैक 1.5 इति सम्मेलनं समारब्धम्। पाकिस्तानात् शिया यात्रिन् नीत्वा इराक देशं प्रति गम्यमानं बसयानं मध्य इराक क्षेत्रे गतरात्रौ दुर्घटनाग्रस्तं सञ्जातं, यस्मिन् न्यूनातिन्यूनं 28 जनाः मृताः। अपि च मालदीवस्य उत्तरभागेषु प्रचण्ड वृष्टा व्यापक जलप्लावनं सञ्जातम्। अथ वार्ताः विस्तरेण। उपराष्ट्रपतिः जगदीप धनखडः उक्तवान् यत् पुनरुत्थानशीलः अफ्रीका देशः उदीयमानं भारतं च दक्षिण सहयोगाय प्रोत्साहनं दातुं शक्नोति इति। नवदिल्ल्याम् अद्य 19तमं CII भारत अफ्रीका व्यापार सम्मेलनम् इत्यस्य उद्घाटनसत्रं सम्बोधयन् श्री धनखडः अवदत् यत् स्वच्छ प्रौद्योगिकी, जलवायु अनुकूल कृषिः, समुद्र सुरक्षा, संपर्क, नील अर्थव्यवस्था इत्यादिषु क्षेत्रेषु भारत अफ्रीका सहयोगस्य विविधावसराः सन्ति। सः अवदत् यत् भारतम् अफ्रीका देशस्य चतुर्थः बृहत्तमः वाणिज्य सहभागी अस्ति। सहैव बृहत्तमलोकतन्त्रस्य गतिशील देशस्य च रूपेण भारतेन अफ्रीका देशेन सह दृढसम्बन्धाः विनिर्मिताः सन्ति। धनखड अवदत् यत् अस्य भारतस्य अफ्रीका व्यापार सम्मेलनस्य विषयः एकस्य भविष्यस्य निर्माणम् इति भारतीय सभ्यतायाः लोकाचारे गभीरतया सन्निहितः अस्ति। धनखडः अवदत् यत् एतत् सम्मेलनम् एकत्रीभवितुं समकालीनानां प्रासंगिकानां च विषयाणां विषये चिन्तनं कर्तुं सर्वेषां कल्याणार्थं सामान्यस्य भविष्यस्य निर्माणार्थं च प्रयत्नानां समन्वयं कर्तुम् अवसरः यच्छति। जिम्बाब्वे देशस्य उपराष्ट्रपतिः डॉक्टर GGDN चिवेंगा अद्य अवदत् यत् भारत अफ्रीका सम्बन्धान् प्रगाढं कर्तुं सुदृढं दृष्टिकोणं महत्वपूर्णम् अस्ति। मॉरिशस देशस्य उपाध्यक्षा मैरी सिरिल एडी बोयसेजोन अवदत् यत् मॉरिशस देशः भारतस्य UPI व्यवस्थां स्वीकृत्य प्रथमः अफ्रीकीय देशः अस्ति। लाइबेरिया देशस्य उपराष्ट्रपति जेरेमिया कपानकोंग अवदत् यत् लाइबेरिया देशः विशेषतः जलविद्युत् परियोजनायाम् अन्येषु विविधेषु उपक्रमेषु च निवेशाय मुक्तः सज्जः च अस्ति। गाम्बिया देशस्य राष्ट्रपतिः मोहम्मद BS जेलो अवदत् यत् गाम्बिया देशः व्यापारार्थं मुक्तः अस्ति। नूतन व्यापार अवसरान् प्रवर्धयितुं मिलित्वा प्रभावपूर्ण संयुक्त उद्यमस्य निर्माणाय च उत्सुकः अस्ति। प्रधानमन्त्री नरेन्द्र मोदी अद्य पोलैण्ड यूक्रेन देशयोः त्रिदिवसीयायां यात्रायां समारभत। अद्य सायंकाले पोलैण्ड देशस्य राजधान्यां वार्सा नगरे मोदीवर्यस्य औपचारिकं स्वागतं भविष्यति। सः जाम साहेब नवा नगर स्मारके, मोन्टे कैसिनो युद्ध स्मारके, कोल्हापुर स्मारके च पुष्पमालां समर्पयिष्यति। पश्चात् सः वार्सा नगरे एकस्मिन् सामुदायिक कार्यक्रमे भागं गृहीत्वा तत्रत्य भारतीय समुदायेन सह संवादमपि विधास्यति। अद्य नवदिल्ल्यां द्विदिवसीयं यूरोपीय संघ भारत ट्रैक 1.5 इति सम्मेलनं समारब्धम्, यस्मिन् अन्तर्जालमाध्यमैः चरमपन्थिभिः समुत्थापितं संकटम् उद्दिश्य अपि च आतंकी अभिनेत्रिभिः अन्तर्जालपटलेषु समुत्पादितानां विभीषिकानां च विषये संयुक्तरूपेण प्रतीकारस्य उपायान् अन्वेष्टुं चर्चा क्रियते। अद्य नवदिल्ल्यां यूरोपीय संघ भारत सम्मेलने जनसमूहं सम्बोधयन् भारते यूरोपीय संघस्य राजदूतः हर्वे डेल्फिन भयोत्पादनेन उद्भूतानां समस्यानां निवारणार्थम् अन्तर्जालमाध्यमेन चरमपन्थ प्रचारं विरुध्य संयुक्त क्षेत्रीय प्रयासस्य आह्वानम् अकरोत्।
भारतस्य पूर्व विदेश सचिवः जवाहरलाल नेहरू विश्वविद्यालयस्य वर्तमान कुलपतिः च डॉक्टर कवल सिब्बलः अवदत् यत् अन्तर्जालमाध्यमेन भयोत्पादक सामग्रीणां विषये द्विदिवसीय चर्चा सारभूता भविष्यति इति। सः इदमपि अकथयत् यत् अस्याः समस्यायाः निवारणाय अन्ताराष्ट्रिय सहयोगस्य आवश्यकता वर्तते। यूरोपीय संघः वैश्विक आतंकवाद निरोध परिषदेन विदेश मन्त्रालयेन च सम्मिल्य अन्तर्जाल माध्यमेन आतंकोपादक विषयवस्तूनां निवारण विषये अस्य सम्मेलनस्य आयोजनं कृतम्। अनेन सम्मेलनेन दक्षिण एशिया यूरोप देशयोः विशेषज्ञाः, नीतिनिर्मातारः, शिक्षाविदाः, विधि प्रवर्तन अधिकारिणश्च एकत्री भविष्यन्ति, ये डिजिटल उग्रवादं विरुध्य युद्धे अग्रे सन्ति। संस्कृत वार्तायाः संस्करणम् इदानीम् आकाशवाणीतः प्रसार्यते। सममेव अयं कार्यक्रमः आकाशवाण्याः अन्तर्जालपटले www.newsonair.gov.in इत्यत्र अथ न्यूज़ ऑन एआईआर इति चलदूरभाषीय तन्त्रांशे अपि उपलब्धो भविष्यति। पाकिस्तानात् यात्रीन् नीत्वा इराक देशं प्रति गम्यमानं बसयानं मध्य इराक क्षेत्रे गतरात्रौ दुर्घटनाग्रस्तं सञ्जातम्, यस्मिन् न्यूनातिन्यूनं 28 जनाः मृताः। बसयाने 51 तीर्थयात्रिणः आसन्। इमाम हुसैनस्य बलिदानस्य 40तमस्य दिवसस्य संस्मरणावसरे एकस्मिन् महत्वपूर्णे शिया उत्सवे अरबाइन इत्यत्र गच्छन्ति स्म। अद्य अन्यायाम् एकस्यां घटनायां सिस्तान बलूचिस्तान प्रान्तयोः बसयान दुर्घटनायां 6 जनाः मृताः, 18 जनाः च व्रणिताः अभवन्। प्रधानमन्त्री नरेन्द्र मोदी आरबीआई इत्यस्य निदेशकाय शशिकान्त दासाय ग्लोबल फाइनेंस सेंट्रल बैंकर रिपोर्ट्स कार्ड्स 2024 इत्यस्मिन् निरन्तरं द्वितीयवारं A+ रेटिंग इत्येतत् प्राप्तुं वर्धापनानि अयच्छत्। सामाजिक सञ्चारपटले श्रीमोदी अकथयत् यत् एषा आरबीआई इत्यत्र नेतृत्वं, आर्थिक वृद्धिं, स्थिरतां च सुनिश्चेतुं शशिकान्त दासस्य तस्य कार्यकालस्य च मान्यता अस्ति इति। जम्मूकश्मीर प्रदेशे सीमावर्ती जनपदे राजौरी मण्डले सुरक्षासैनिकाः भूगतस्य आतंकिनः गुप्तस्थानस्य रहस्योद्घाटनं कृतवन्तः। सीमावर्ती जनपदस्य दरहाल क्षेत्रे सागरावत वनक्षेत्रे च आरक्षकाणां, सेनायाः सीआरपीएफ इत्यस्य च संयुक्तदलस्य परिवेष्टन अन्वेषण कार्यकाले ह्यः एतत् गुप्तस्थानम् अनावृतम्। अन्वेषणस्य आरम्भात् पूर्वं गुप्तस्थानस्य उपयोगेन आतंकिनः पलायनं कर्तुं समर्थाः अभवन्। अनेन अभियानस्य समये कोऽपि न गृहीतः। उधमपुर जनपदस्य बसन्तगढस्य बलोथा क्षेत्रे सुरक्षासैनिकैः गुहासदृश गुप्तस्थानमपि अनावृतं कृतम्। वसन्तगढ नगरे सोमवासरे आतंकवादिभिः सीआरपीएफ इत्यस्य सैनिकानाम् उपरि, आरक्षकाणां संयुक्त अन्वेषण दलस्य उपरि च गोलिकाप्रहारः कृतः। अगस्त मासस्य 23 दिनाङ्के देशे प्रथमः राष्ट्रियः अन्तरिक्ष दिवसः आचर्यते। अस्मिन् वर्षे अस्य महोत्सवस्य विषयः अस्ति चन्द्रस्पर्शनेन जीवनस्पर्शनं, भारतस्य अन्तरिक्षगाथा इति। राष्ट्रपति द्रौपदी मुर्मू नवदिल्लीस्थे भारतमण्डपे आयोजितस्य मुख्य कार्यक्रमस्य उद्घाटनं करिष्यति। अंतरिक्ष राज्यमन्त्री डॉ जितेन्द्र सिंहः अद्य वार्ताहर सम्मेलनं सम्बोधयन् अवदत् यत् गतवर्षे अस्मिन् दिने चन्द्रयान तृतीयस्य प्रक्षेपण समये विक्रम लैण्डर इत्यस्य चन्द्रमसि सुरक्षितं सरलं च अवरोहणं जातम् आसीत्। मालदीवस्य उत्तरभागेषु प्रचण्डवृष्ट्या व्यापक जलप्लावनं सञ्जातम्। उत्तरक्षेत्रे कुल्लुधुफुशी नगरे अनेकेषां गृहाणां क्षतिः अभवत्। द्वीपसमूहस्य राष्ट्रिय आपद व्यवस्थापन प्राधिकरणम् अवदत् यत् जलप्लावनेन न्यूनातिन्यूनं 69 गृहाणि क्षतिग्रस्तानि अभवन् इति। इतः पूर्वं स्थानीय ऋतुविज्ञान विभागेन हुल्हंगु मानसून इति नाम्ना ख्यातस्य सक्रियस्य दक्षिण मानसून इत्यस्य प्रभावम् अधिकृत्य नारङ्गवार्णिकी सूचना दत्ता आसीत् इति वार्ताः।